इयम् आकाशवाण्याः देहलीकेन्द्रम् अस्ति। संस्कृतसौरभे प्रस्तूयते वार्तालापः, यस्य विषयः अस्ति गीतायां कर्मयोगः। तदर्थम् अस्माभिः सह वार्तालापाय उपस्थिता वर्तते सुनीता बुग्गा महोदया। इयं विदुषी विद्यालये एकस्मिन् शिक्षिका वर्तते, तत्र अध्यक्षपदमपि अलङ्करोति। अहमस्मि पङ्कजः। महोदये, भवत्याः स्वागतम् अस्मिन् कार्यक्रमे। जयसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत् किं कर्माणि घोरे मा नियोजसि केशव। गीतायां कर्म किं भवति, कः योगः भवति? एवं भवत्या पृष्टं यत् गीतायां कर्म किं, कश्च योगः इति, तर्हि तस्य विषये बहु सरलं व्याख्या भविष्यति। गीतायां कर्म नाम यत्किमपि निष्कामभावनया क्रियते तत् कर्म भवति। अपि च गीताविषये उच्यते गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृता। गीतायां कर्म इति पदेन उच्यते यत् कर्म यद्भावः ईश्वरस्य कृते क्रियते, यत्र किमपि बन्धनं न भवति, मोक्षस्वरूपं यत् किमपि क्रियते तत् कर्म इति। इदानीं योगः नाम कः इति चेत् गीतायाम् उच्यते योगः कर्मसु कौशलम्। यत्किमपि कर्म वयं कुर्मः तत्र यदि कुशलता अस्ति, वयं तत्र नैपुण्यं साधयामः, तद् योग इति पदेन अपि वक्तुं शक्यते। अतः कर्मणि कुशलः, कर्म में अनेकप्रकारेण यः कुशलः भवति तादृशं यः कर्म करोति, निष्काम कर्म करोति, एतत् प्रकारं यद् भवति तद् कर्मयोगः इति सामान्यतः वक्तुं शक्यते। मनुष्यः धर्मं जानाति अधर्मम् अपि जानाति, कुतः तस्य प्रवृत्ति अधर्मे एव अधिका भवति? एवं मनुष्यः धर्ममपि जानाति अथवा किं कर्तव्यम् इत्यपि जानाति, किं न कर्तव्यम् इत्यपि जानाति, किन्तु प्रायशः दृश्यते यत् जनानां प्रवृत्तिः यत् न कर्तव्यं, यत् निषिद्धं वर्तते तत्रैव अधिका भवति। एतद्विषये एकः श्लोकः अपि श्रूयते, जानामि धर्मं न च मे प्रवृत्तिः, जानाम्यधर्मं न च मे निवृत्तिः। उच्यते अहं तत्र दुर्योधनस्य विषये अस्ति। दुर्योधनः वदति अहं को नाम धर्मः, अर्थात् किं कर्तव्यं किं न कर्तव्यम् उभयमपि जानामि, किन्तु तथापि मम प्रवृत्तिः तु सर्वदापि अधर्मे एव भवति। जनानां प्रवृत्तिः अधर्मे एव भवति, यतोहि अधर्मस्य यत् फलं भवति तत् क्षणिककालं यावत् बहु लाभकरं भवति। यथा वयं किञ्चित् कस्यचित् आहरामः तदा अस्माकं कृते बहु लाभदायकम् अस्ति इति चिन्त्यते, किन्तु तस्य मुख्यं फलं तु कष्टकारकमेव। अतः जनाः अकर्म यदस्ति, निषिद्धं यदस्ति तत्र अधिकाः प्रवृत्ताः भवन्ति। लोके अस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। गीतायां सांख्ययोगा एवं कर्मयोगा प्रतिपादिता, उभयोः का भवति भेदः? एवं गीतायां कर्मयोग विषये चर्चावसरे तृतीय अध्यायस्य तृतीये श्लोके अर्जुनः पृच्छति लोकेऽस्मिन् द्विविधा प्रोक्ता निष्ठा द्विविधा प्रोक्ता अस्ति, एकं तु ज्ञानयोगम् एकं तु कर्मयोगम्। ज्ञानयोगम् इति पदेन सांख्ययोगम् इति गृह्यते, कर्मयोगेन यद् अस्माभिः कर्म तद्विषयकं यः योगः तद् गृह्यते। तदा उच्यते सांख्ययोगो नाम ज्ञानयोगः, ज्ञानयोगः कर्मयोगः इति द्विविधा योगः गीतायां प्रोक्तः। ज्ञानयोगस्तु उत्कृष्टाः ये भवन्ति तेषां कृते सरलं भवति, कर्मयोगस्तु सामान्यानां कृते अपि सरलं भवति। अतः कर्मयोग एव अस्माकं सामान्यजनानाम् उपयोगाय अधिकं भवति। किम् अकर्मविनैव संन्यासः सम्भवति? नैव,
अकर्म विना संन्यासः कथमपि न संभवति, यतोहि गीतायामेव एकः श्लोकः वर्तते, न हि कश्चित् क्षणमपि जातु तिष्ठत् अकर्मकृत्। अर्थात यः कोऽपि जनः नास्ति यः एकमपि क्षणं कर्म विना वसति। अर्थात प्रतिपलं प्रतिक्षणं जनैः कर्म तु क्रियते एव। अतः अकर्म कृत्वा कर्म विना तु संन्यासः कदापि न संभवति। एकोऽपि जनः नास्ति यः कर्म न करोति। सर्वैः अपि जनैः प्रतिपदं प्रतिक्षणं कर्म क्रियमाणम् एव वर्तते। किं कर्मयोगे जनाः कर्मफलं वाञ्छति? आम्, कर्मयोगे जनाः कर्मफलं वाञ्छन्ति, किन्तु तत् कर्मफलम् एतादृशं कर्मफलं नास्ति यद् लोके प्रसिद्धं। लोके अस्माकं कर्म यद् भवति तस्य एकं फलं निश्चितमस्ति। यथा कश्चन अध्ययनं करोति चेत् तस्य ज्ञानसम्पादनं फलं, कश्चन पापं करोति चेत् तस्यापि किञ्चित् फलमस्ति, कश्चन भोजनं पचति चेत् तस्यापि एकं फलमस्ति, अहं भोजनं करोमि चेत् तस्यापि एकं फलमस्ति, क्षुधा निवारणम् इत्यादि। तादृशं फलं नैव इच्छति, उच्यते एव निष्काम कर्म, किन्तु तस्य फलं तु भिन्नमेव अस्ति, तद् भौतिकं फलं न भवति। आसक्तिरहितं कर्म किमर्थं कर्तव्यम्? वस्तुतः यत्किमपि कर्म क्रियते तत्र लेशमात्रेण तु आसक्तिः भवति एव। आसक्तिः नाम का? अनुरागः। यत्किमपि कर्म क्रियते तत्र यदि अस्माभिः फलम् इष्टं तर्हि तद् फलम् उद्दिश्य क्रियमाणं कर्म। अनन्तरं गीतायाम् उच्यते अस्माभिः कार्यं कर्तव्यं, कर्म कर्तव्यं, फले चिन्ता नैव करणीया। अतः आसक्तिरहितं कर्म एव कर्तव्यं, येन बन्धनं न जायते। यदि कस्यचित् आसक्तिः नाम फलम् उद्दिश्य क्रियमाणं कर्म, यदि पुनः फलं प्राप्यते चेत् अस्माकं बन्धनं न समाप्यते। बन्धनसमाप्तये आसक्तिरहितं कर्म एव कर्तव्यम्। किम् अन्यं जनं दृष्ट्वा अस्माभिः अपि त्यागः करणीयः? नैव, अन्यं जनं दृष्ट्वा अस्माभिः त्यागः क्रियते चेत् सः त्यागः न भवति। वस्तुतः सः तु अनुकरणं, तत्तु अनुकरणमस्ति। यथा कश्चन सन्न्यासी अस्ति, तं सन्न्यासिनं दृष्ट्वा अहमपि मम गृहत्यागं करोमि, तर्हि तत् येन सन्न्यासिना यत् साधितं तत् मया साधितं न भवति। अहं तु केवलं तस्य अनुकरणं मात्रं कुर्वन् अस्मि। अनुकरणेन फलप्राप्तिः न भवति। तस्य काचित् अन्या प्रकृतिः, तस्य काचित् तस्य सन्न्यासिनः अथवा यं दृष्ट्वा अहम् अनुकरणं कुर्वन् अस्मि तस्य अन्या प्रवृत्तिः, अन्या प्रकृतिः, मम अन्या प्रवृत्तिः, अन्या प्रकृतिः। अतः मम प्रवृत्तिः, मम प्रकृत्यनुसारं मया कर्म कर्तव्यं, मया योगः करणीयः, मया तपः आचरणीयम्, एतादृशं कर्तव्यम्। अतः कञ्चित् अन्यं दृष्ट्वा अस्माभिः एतादृशः त्यागः अथवा तत्सर्वं न कर्तव्यम्। वस्तुतः गीतायां तु उच्यते यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। उक्तमस्ति जनाः श्रेष्ठाः यस्य आचरणं कुर्वन्ति तत् अस्माभिरपि पालनीयम्। किन्तु कश्चन सन्न्यासं गृहीतवान्, तर्हि सन्न्यासं स्वीकृतवान्, तर्हि तत् सन्न्यासं दृष्ट्वा अस्माभिरपि सन्न्यासः साक्षात् न स्वीकरणीयः, अपि तु तत्र अस्माभिः तेन केन मार्गेण किं कृतं, क्या एवं तेन कृतं येन अयं सन्न्यासः तेन प्राप्तः, तस्मिन् मार्गे अस्माभिः गन्तव्यं, न तु साक्षात् तं दृष्ट्वा सन्न्यासः स्वीकरणीयः, अपि तु सः विधिः अनुसरणीयः येन विधिना कश्चन श्रेष्ठः जनः श्रेष्ठतां प्राप्तवान् अस्ति, न तु साक्षात् अनुकरणं करणीयम्। गीतायाः अस्माकं जीवने कथम् उपयोगिता भवति? एवं गीतायाः यदि उपयोगितां पश्यामः तर्हि गीता तु
अपार संसारवदस्ति, ज्ञानराशिः अस्ति, यस्यां सर्वविधस्याः समस्यायाः सर्वविधायाः समस्यायाः निवारणं प्राप्यते। यथा जनाः यदि मैनेजमेंट विषये ज्ञातुम् इच्छन्ति, सेल्फ कॉन्शियसनेस विषये ज्ञातुम् इच्छन्ति, कॉन्शियसनेस विषये ज्ञातुम् इच्छन्ति, आरोग्य विषये ज्ञातुम् इच्छन्ति, यत् किमपि इच्छन्ति तत् सर्वमपि गीतायां प्रतिपादितं वर्तते। इदानीम् अयं प्रपञ्चः गीताम् एकम् उपायरूपेण स्वीकरोति, यत्र यथा आवश्यकता भवति तत्र तथा गीता अस्माकं पुरस्तात् एकम् उपायं स्वीकृत्य उपस्थिता भवति। एवं च गीतायाः विषये अन्यदपि वक्तुं शक्यते। गीतायाम् अनेके योगाः प्रतिपादिताः, कर्मयोग, कर्मसन्न्यासयोग, भक्तियोग, एतादृश अनेके योगाः प्रतिपादिताः। ते च अस्माकं जीवने अत्यन्तम् उपकारकाः सन्ति। अतः गीतायाः वैशिष्ट्यविषये तु किमपि वक्तुं न शक्यते। एवं च अस्माभिः वक्तुं शक्यते, गीता या अस्ति सा तु एकं ज्ञानराशिः, यस्याम् अस्य लोकस्य सर्वाः अपि समस्याः तासां निराकरणं च अन्तर्निहितं भवति। गीतायाम् इदानीं कर्मसंयोगविषये यदि अस्माभिः चिन्त्यते तर्हि ये च जनकादयः आसन्, गीतायाम् एकः श्लोकः वर्तते, कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। कर्म कुर्वन्नेव, इदानीम् उच्यते खलु, यदि वयं कर्म कुर्मः तर्हि तस्य कर्मणः किञ्चित् फलं भवति, फलेन बन्धनं भवति इति चेत् तथा किमपि नास्ति। बहवः जनकादयः ये ऋषयः आसन्, राजानः आसन्, ते कर्म कुर्वन्नेव संसिद्धिं प्राप्तवन्तः, स्वात्मानं ज्ञातवन्तः। स्वात्मज्ञानोत्तरं क्रियमाणं कर्म बन्धनं न करोति। अर्थात् यदि वयम् अहं कः, अहं कुतः सम्बद्धः इत्यादि विषयं यदि जानीमः, ततः परं यत् कर्म क्रियते तत् कर्म कदापि बन्धनं न कारयति। तर्हि बन्धनरहितं कर्म यद् भवति तत्तु कदापि निष्फलं न भवति, तस्य आत्मज्ञाने फलं भवति। इदानीम् एकः इतोपि प्रसङ्गः आगच्छति। तत्र पृच्छति कि यतोहि यद् कर्म क्रियते तर्हि तस्य फलं सर्वैः प्राप्यते एव, अयं नियमः तु सर्वेभ्यः अस्ति। तर्हि किं कर्मणः यद् नियमस्ति तत् कृष्णेन अपि भोक्तव्यं वा, अथवा केवलं सामान्यजनैः भुज्यते कर्मणः यत् फलमस्ति, अथवा सर्वैः? तदानीम् उच्यते, ये कर्मणि आसक्ताः भवन्ति, ये कर्मणि तैः तु यत् कर्म क्रियते तस्य फलं तैरेव भुज्यते। सर्वस्यापि फलस्य कर्मणः एकं फलं भवति, तस्य फलस्य भोगः करणीयः एव भवति। किन्तु कश्चन ज्ञानी अस्ति, तस्य फलं कर्मणः न भवति, यतोहि सः आसक्तिरहितं कर्म करोति। आसक्तिरहितस्य कर्मणः किमपि फलं न भवति। तेन फलेन सः उत्तमं मार्गं गच्छति, एकम् उन्नतं साधनं स्थापयति, तत् साधनम् अन्ये जनाः अनुवर्तन्ति। तदेव गीतायाम् अदुक्तं, यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः। तर्हि तत् फलम् उपदिश्य अन्ये अपि गन्तुम् अर्हन्ति। एतावता वयं शृण्वन्तः आस्म संस्कृतसौरभे वार्तालापे गीतायां कर्मयोगः इति विषये। अस्माभिः सह उपस्थिता आसीत् सुनीता बुग्गा महोदया। अहं कार्यक्रमम् अमुम् अत्रैव समापयामि।